श्रीकृष्णस्तोत्रम् वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राधाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्चयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेश शङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम् इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रं यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राधाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्चयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेश शङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम् इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रं यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राधाज्ञापरिपालकं ध्यायन्ते योगिने योगान्
सिद्धः सिद्धेश्वराश्चयम् तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेशशङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम् इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रम् यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राधाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्चयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेशशङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम् इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रम् यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राधाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्चयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेशशङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं
योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम् इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रम् यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः। वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राधाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्चयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेश शङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम् इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रम् यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः। वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राधाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्चयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेश शङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रम् यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः। वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण
वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राद्धाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्रयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेश शङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रं यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राद्धाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्रयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेश शङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रं यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राद्धाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्रयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेश शङ्गिकः
सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रम् यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः। वन्दे नौघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं राधेशं राधिकाप्राण वल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलैस्थितं राधानुगं राधिकेष्टं राधाप्रहतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तं राधाहत्पद्ममध्ये च वसन्तं सततं शुभं राधासहचरं सस्व द्राधाज्ञापरिपालकं ध्यायन्ते योगिने योगान् सिद्धः सिद्धेश्वराश्रयं तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनं सेवन्ते सततं सन्तो शेषब्रह्मेश शङ्गिकः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनं निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनं यः सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं बीजं नानावताराणां सर्वकारणकारणं वेदवेद्यं वेदबीजं वेदकारणकारणं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनं इत्येवमुक्त्वा गन्धर्व पपात धरणीतले नमाम दण्डवद्भूमो देवदेवं परात्परम् इति तेन कृतं स्तोत्रम् यः पठेत् प्रियतः शुचिः इहैव जीवनमुक्तश्च परं याति परां गतिं हरिर्भक्तिं हरिर्दास्यं गोलोके च निरामयः पार्षदप्रवर्त्वं च लभते नात्र संशयः। इति श्रीकृष्णस्तोत्रम् श्रीकृष्णार्पणमस्तु। ओम श्री वासुदेवाय नमः।